ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतम् अष्टमस्कन्धम् अथ दशमोऽध्याय। श्रीशुक उवाच इति दानवदैत्येया नाविन्दन्नमृतं नृपा युक्ता कर्मणि यत्ताश्च वासुदेवपराङ्मुखा साधयित्वामृतं राजन् पाययित्वा स्वगान् सुरान् पश्यतां सर्वभूतानां ययौ गरुडवाहन सप्तनानां परामृद्धिं दृष्ट्वा ते दिदिनन्दना अमृष्यमाणा उत्पेदुर्देवान् प्रत्युद्धतायुधा ततः सुरगणा सर्वे सुधया पीडयैधिता प्रदिसंयुयुधुः शस्त्रैर्नारायणपदाश्रया तत्र दैवासुरो नाम रणः परमदारुणः रोदस्युदन्वतो राजंस्तुमुलो रोमहर्षण तत्रान्योन्यं सप्तनास्ते संरब्धमनसोरणे समासाद्यासिभिर्बाणैर्निजघ्नुर्विविधायुधे शङ्खतूर्यमृदङ्गानां भेरिरडमरिणां महान् हस्त्यश्वरधपत्तीनां नततां निःस्वनोऽभवत् रथिनो रथिभिस्तत्र पत्तिभिः सह पत्तया हयाहयैरिभाश्चेभैः समसञ्जन्तसंयुगे उष्ट्रै केचिदिभै केचिदपरे युयुदुःखरै केचित् गौर्यमृगै वृक्षैर्द्युबिभिर्हरिभिर्भडा रुद्रै कङ्गैर्बगैरन्ये शेनभासैस्तिमिङ्गलै शरभैर्महिषैर्गड्गैर्गोवृषैर्गवयारुणै शिवाभिराकुभिः केचित् कृकलासे शरैर्नरे बस्तैरेके कृष्णसारैर्हंसैरन्ये च सूकरै अन्ये जलस्थलखगे सत्त्वे विकृतविग्रहे सेनयोरुभयो राजन् विशुस्ते राजन् विविशुस्ते ग्रदो ग्रदा चित्रध्वजपटे राजन्नापतत्रे सितामले महाधने वज्रदण्डैर्वजनेर्बार्हचामरे वादोद्धूतोत्तरोष्णीषे अर्चिर्भिर्वर्मभूषणे स्फुरद्भिर्विशते शस्त्रे सुतरां सूर्यरश्मिभिः देवदानववीराणां द्वजिन्यौ पाण्डुनन्दन रेचदुर्वीरमालाभिर्यादसामिव सागरौ वैरोचनो बलिसङ्ख्ये सोऽसुराणां च मूपति यानं वैहायसं नाम कामगं मया निर्मितं सर्वसाङ्ग्रामिकोपेदं सर्वाश्चर्यमयं प्रभो अप्रतर्क्यमनिर्देश्यं दृश्यमानमदर्शनम् आस्थितस्तद्विमानाग्र्यं सर्वानीकादिपैर्वृतः वालव्यजनछत्राग्रै रेजे चन्द्र इवोदये तस्यासन् सर्वतो यानेर्यूधानां पदयोऽसुरा नमुजिशम्बरो बाणो विप्रचित्तिरयो मुख द्विमूर्धा कालनाभोदा प्रहेदिर्हेदिरिल्वला शकुनिर्भूतसंतापो वज्रदंष्ट्रो विरोचन हयग्रीवशङ्कुशिरा कपिलो मेघदुन्दुभिः तारकश्चक्रधृक् शुम्भो निशुम्भो जम्ब उत्कला अरिष्टोरिष्टनेमिश्च मयश्च त्रिपुराधिपा अन्ये पौलोमकालेया निवादकवचादया अलब्धभागा सोमस्य
केवलं क्लेशभागिनः सर्व एते रणमुखे बहुशो निर्जितामरा सिंहनादात् विमुञ्चन्त शङ्कादत्मुर्महारवान् दृष्ट्वा सपत्नानुत्सिक्तान् बलभित्कुपितो भृशम् ऐरावतं धिक्करिणमारूढ शुशुभे स्वराट् यथा स्रवत्प्रस्रवणमुदयाद्रिमहर्पति तस्यासन् सर्वदो देवा नानावाहध्वजायुधा लोकपाला सगगणैर्वायुग्निवरुणादया तेऽन्योन्यमभिसंसृत्य क्षिपन्तो मर्मभिर्मिथा आह्वयन्तो विशन्दोऽग्रे युयुधुर्द्वन्द्वयोधिना युयोधबलिरिन्द्रेण तारकेण गुहोऽस्यता वरुणो हेदिना युध्यन्मित्रो राजन्प्रहेतिना यमस्तु कालनाभेन विश्वकर्मामयेन वै शम्बरो युयुधे त्वष्ट्रा सवित्रा तु विरोचना अपाराचितेन नमुजिरश्विनौ वृषपर्वणा सूर्यो बलिसुतेर्देवो बाणज्येष्ठैः शतेन च राहुणा च तथा सोमः पुलोम्ना युयुधे नीला निशुम्भशुम्भयोर्देवी भद्रकाली तरस्विनी वृषाकपिस्तु जम्भेन महिषेण विभावसु इल्वलः सह वादाभिर्ब्रह्मपुत्रैररिन्दमा कामदेवेन दुर्मर्षा उत्कलो मातृभिः सह बृहस्पतिशोषनसा नरकेण शनैश्चरा मरुतो निवातकवचै कालेयैर्वसवो मरा विश्वे देवास्तु पौलोमै रुद्रा क्रोधवशी सह त एव माजावसुरासुरेन्द्रा द्वन्द्वेन संहत्य च युध्यमाना अन्योन्यमासाद्य निजघ्नुरोचसा जिहीषवस्तिष्णशरासितोमरे भुशुण्डिभिश्चक्रगदष्टिपट्टिशै शक्त्युल्मुखै प्रासपरश्वधैरपि निस्त्रिंशभल्ले परिखे समुद्गरे सभिन्दिपालेश्च शिरांसि चिच्छिदु गजास्तुरङ्गा सरधापदातया सारोहवाहा विविधा विखण्डिता निगृत्तबाहुरुशिरोधराङ्क्रया छिन्नध्वजेष्वासदनुत्रभूषणा तेषां पदाखादरथाङ्गचूर्णिता मायोधनादुल्बण उत्थितस्तदा रेणुर्दिशखं द्युमणिं च छादयन् निवर्तताश्रुतिभिः परिप्लुताद् शिरोभिरुद्धूतकिरीटकुण्डले संरभदृग्भिः परिदष्टदच्छतै महाभुजे साभरणे सहायुधे सा प्रास्तृता भूकरभोरुभिर्बभौ कबन्धास्तत्र चोत्पेदु पतितः स्वशिरोक्षिभिः उद्यतायुधदोर्दण्डे राधावन्दो भटान्मृते बलिर्महेन्द्रं दशभिस्त्रिभिरैरावतं शरे चतुर्भिश्चतुरो वाहानेकेनारोहमार्चयत् स तानापतदशक्रस्तावद्भिः शीघ्रविक्रमा चिच्छेदनिशितेर्भल्ले रसम्प्राप्तान् हसन्निव तस्य कर्मोत्तमं वीक्ष्य दुर्मर्षः शक्तिमाददे तां ज्वलन्तीं महोत्काभां हस्तस्थामच्चिनद्धरि ततः शूलं ततः प्रासं ततस्तोमरमृष्टया यद्यच्छत्रं समादद्यात् सर्वं तदच्चिनद्विभु ससर्जाधासुरीं मायामन्तर्धानगदोऽसुरा ततः प्रादुरभूश्चैला सुरानीकोपरि प्रभो
ततो निभेदुस्तरवो दह्यमानादवाग्निना शिलासडङ्गशिखराश्चूर्णयन्त्योद्युषद्बलम् महोरगासमुत्पेदुर्दन्तशूकासवृच्छिका सिंहव्याघ्रवराहाश्च मर्दयन्तो महागजान् यादुधान्यश्च सदश शूलहस्ता विवाससा छिन्दिबिन्धीदि वादिन्यस्तथा रक्षो गणा प्रभो ततो महाघना व्योम्नि गम्भीरपरुषस्वना अङ्गारान्मुमुजुर्वादेराहता स्तनयित्नवा सृष्टो दैत्येन सुमहान् वह्निश्वसनसारथि सांवर्तक इवात्युग्रो विबुधद्विजिनीमथाक् ततः समुद्र उद्वेला सर्वदा प्रत्यदृश्यत प्रचण्डवादेरुद्धूततरङ्गावर्तभीषणा एवं दैत्यैर्महामायैरलक्ष्यगतिभीषणे सृज्यमानासु मायासु विषेदुः सुरसैनिका न तत्प्रतिविधिं यत्र विदुरिन्द्रादयो नृपा त्यादप्रादुरभूत्तत्र भगवान् विश्वभावना ततः सुपर्णां सकृदाङ्घ्रिपल्लवा विशङ्कवासा नवकञ्चलोचना अदृश्यताष्टायुधबाहुरुल्लसश्रीकौस्तुभानर्घ्य किरीटकुण्डला ॐ नमो भगवते वासुदेवाय तस्मिन् प्रविष्टे सुरकूटकर्मजा मायाविनेशुर्महिना महीयसा स्वप्नो यदा हि प्रतिबोध आगते हरिस्मृतिः सर्वविपद्विमोक्षणं दृष्ट्वा मृदे गरुडवाहमिभारिवाह आविद्यशूलमहिनो ददकालनेमि तल्लीलया गरुडमूर्ध्नि पदद्गृहीत्वा तेनाहनन्नृप सवाहमरिं प्रदीश मालीसुमाल्यतिबलौ युधि पेदतुर्यचक्रेण कृत्तशिरसा वदमाल्यवांस्तम् आहत्य तिक्मगदयाहनदण्डजेन्द्रं तावच्चिरोचिनधरेर्न ततोरिणाद्य श्रीहरये नमः श्रीकृष्णार्पणमस्तु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे देवासुरसङ्ग्रामे दशमोऽध्याय सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायणाखिलगुरो भगवन्नमस्ते।